ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता चतुर्थोऽध्यायः। चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इमं विवस्वते योगम्। इमं विवस्वते योगम्। प्रोक्तवानहमव्ययम्। प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह। विवस्वान्मनवे प्राह। मनुरिक्ष्वाकवे ब्रवीत्। मनुरिक्ष्वाकवे ब्रवीत्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम्। एवं परम्परा प्राप्तम्। इमं राजर्षयो विदुः। इमं राजर्षयो विदुः। सकाले नेह महता। सकाले नेह महता। योगो नष्टः परन्तप। योगो नष्टः परन्तप। एवं परम्परा प्राप्तमिमं राजर्षयो विदुः। एवं परम्परा प्राप्तमिमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परन्तप। सकाले नेह महता योगो नष्टः परन्तप। एवं परम्परा प्राप्तमिमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परन्तप। एवं परम्परा प्राप्तमिमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेऽद्य। स एवायं मया तेऽद्य। योगः प्रोक्तः पुरातनः। योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति। भक्तोऽसि मे सखा चेति। रहस्यं ह्येतदुत्तमम्। रहस्यं ह्येतदुत्तमम्। स एवायं मया तेऽद्य योगः प्रोक्तः पुरातनः। स एवायं मया तेऽद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। स एवायं मया तेऽद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। स एवायं मया तेऽद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं चेतदुत्तमम्। अर्जुन उवाच। अर्जुन उवाच। अपरं भवतो जन्म। अपरं भवतो जन्म। परं जन्म विवस्वतः। परं जन्म विवस्वतः। कथमेतद्विजानीयान्। कथमेतद्विजानीयान्। त्वमादौ प्रोक्तवानिति। त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परं जन्म विवस्वतः। अपरं भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति। कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच। श्रीभगवानुवाच। बहूनि मे व्यतीतानि। बहूनि मे व्यतीतानि। जन्मानि तव चार्जुन। जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि। तान्यहं वेद सर्वाणि। न त्वं वेत्थ परन्तप। न त्वं वेत्थ परन्तप। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा। अजोऽपि सन्नव्ययात्मा। भूतानामीश्वरोऽपि सन्। भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय। प्रकृतिं स्वामधिष्ठाय। सम्भवाम्यात्ममायया। सम्भवाम्यात्ममायया। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य। यदा यदा हि धर्मस्य। ग्लानिर्भवति भारत। ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य। अभ्युत्थानमधर्मस्य। तदात्मानं सृजाम्यहम्। तदात्मानं सृजाम्यहम्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां। परित्राणाय साधूनां। विनाशाय च दुष्कृतां। विनाशाय च दुष्कृतां। धर्म संस्थापनार्थाय। धर्म संस्थापनार्थाय। संभवामि युगे युगे। संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम्। जन्म कर्म च मे दिव्यम्। एवं यो वेत्ति तत्त्वतः। एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म। त्यक्त्वा देहं पुनर्जन्म। नैति मामेति सोऽर्जुन। नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा। वीतरागभयक्रोधा। मन्मया मामुपाश्रिताः। मन्मया मामुपाश्रिताः। बहवो ज्ञानतपसा। बहवो ज्ञानतपसा। पूता मद्भावमागताः। पूता मद्भावमागताः। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः। बहवो ज्ञानतपसा पूता मद्भावमागताः। बहवो ज्ञानतपसा पूता मद्भावमागताः। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः। बहवो ज्ञानतपसा पूता मद्भावमागताः। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः। बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते। ये यथा मां प्रपद्यन्ते। तांस्तथैव भजाम्यहम्। तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिम्। काङ्क्षन्तः कर्मणां सिद्धिम्। यजन्त इह देवताः। यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके। क्षिप्रं हि मानुषे लोके। सिद्धिर्भवति कर्मजा। सिद्धिर्भवति कर्मजा। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टम्। चातुर्वर्ण्यं मया सृष्टम्। गुणकर्म विभागशः। गुणकर्म विभागशः। तस्य कर्तारमपि माम्। तस्य कर्तारमपि माम्। विद्यकर्तारमव्ययम्। विद्यकर्तारमव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। तस्य कर्तारमपि कर्तारमपि मां विद्ध्यकर्तारमव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्ध्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति। न मां कर्माणि लिम्पन्ति। न मे कर्मफले स्पृहा। न मे कर्मफले स्पृहा। इति मां योऽभिजानाति। इति मां योऽभिजानाति। कर्मभिर्न स बध्यते। कर्मभिर्न स बध्यते। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म। एवं ज्ञात्वा कृतं कर्म। पूर्वैरपि मुमुक्षुभिः। पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वम्। कुरु कर्मैव तस्मात् त्वम्। पूर्वैः पूर्वतरं कृतम्। पूर्वैः पूर्वतरं कृतम्। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति। किं कर्म किमकर्मेति। कवयोऽप्यत्र मोहिताः। कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि। तत्ते कर्म प्रवक्ष्यामि। यज्ञात्वा मोक्षसे शुभात्। यज्ञात्वा मोक्षसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यपि बोद्धव्यम्। कर्मणो ह्यपि बोद्धव्यम्। बोद्धव्यं च विकर्मणः। बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यम्। अकर्मणश्च बोद्धव्यम्। गहना कर्मणो गतिः। गहना कर्मणो गतिः। कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यं च विकर्मणः। कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत्। कर्मण्यकर्म यः पश्येत्। अकर्मणि च कर्म यः। अकर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु। स बुद्धिमान् मनुष्येषु। स युक्तः कृत्स्नकर्मकृत्। स युक्तः कृत्स्नकर्मकृत्। कर्मण्यकर्म यः पश्येदकर्मणि च कर्म यः। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। कर्मण्यकर्म यः पश्येदकर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भाः। यस्य सर्वे समारम्भाः। कामसङ्कल्पवर्जिताः। कामसङ्कल्पवर्जिताः। ज्ञानाग्निदग्धकर्माणम्। ज्ञानाग्निदग्धकर्माणम्। तमाहुः पण्डितं बुधाः। तमाहुः पण्डितं बुधाः। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः। ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः। ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः। ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गम्। त्यक्त्वा कर्मफलासङ्गम्। नित्यतृप्तो निराश्रयः। नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि। कर्मण्यभिप्रवृत्तोऽपि। नैव किञ्चित् करोति सः। नैव किञ्चित् करोति सः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा। निराशीर्यत चित्तात्मा। त्यक्त सर्वपरिग्रहः। त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म। शारीरं केवलं कर्म। कुर्वन्नाप्नोति किल्बिषम्। कुर्वन्नाप्नोति किल्बिषम्। निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः। निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो। यदृच्छालाभसन्तुष्टो। द्वन्द्वातीतो विमत्सरः। द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च। समसिद्धावसिद्धौ च। कृत्वापि न निबध्यते। कृत्वापि न निबध्यते। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य। गतसङ्गस्य मुक्तस्य। ज्ञानावस्थितचेतसः। ज्ञानावस्थितचेतसः। यज्ञायाचरतः कर्म। यज्ञायाचरतः कर्म। समग्रं प्रविलीयते। समग्रं प्रविलीयते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः। यज्ञायाचरतः। कर्म समग्रं प्रविलीयते। यज्ञायाचरतः कर्म समग्रं प्रविलीयते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। हरि ब्रह्मार्पणं ब्रह्म हविः। ब्रह्मार्पणं ब्रह्म हविः। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मकर्म समाधिना। ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञम्। दैवमेवापरे यज्ञम्। योगिनः पर्युपासते। योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञम्। ब्रह्माग्नावपरे यज्ञम्। यज्ञेनैवोपजुह्वति। यज्ञेनैवोपजुह्वति। दैवमेवापरे यज्ञं योगिनः पर्युपासते। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनिन्द्रियाण्यन्ये। श्रोत्रादीनिन्द्रियाण्यन्ये। संयमाग्निषु जुह्वति। संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्या। शब्दादीन् विषयानन्या। इन्द्रियाग्निषु जुह्वति। इन्द्रियाग्निषु जुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते जुह्वति ज्ञानदीपिते। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञा द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः यतयः संशितव्रताः। द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। अपाने जुह्वति प्राणम् अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः प्राणायामपरायणाः। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो। सर्वेऽप्येते यज्ञविदो। यज्ञक्षपितकल्मषाः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो। सर्वेऽप्येते यज्ञविदो। यज्ञक्षपितकल्मषाः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। यज्ञशिष्टामृतभुजो। यज्ञशिष्टामृतभुजो। यान्ति ब्रह्म सनातनम्। यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्त्य यज्ञस्य। नायल्लोकोऽस्त्य यज्ञस्य। कुतोऽन्यः कुरु सत्तमा। कुतोऽन्यः कुरु सत्तमा। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा। नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा। एवं बहुविधा यज्ञा। एवं बहुविधा यज्ञा। वितता ब्रह्मणो मुखे। वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान्। कर्मजान् विद्धितान् सर्वान्। एवं ज्ञात्वा विमोक्ष्यसे। एवं ज्ञात्वा विमोक्ष्यसे। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञात्। श्रेयान् द्रव्यमयाद्यज्ञात्। ज्ञानयज्ञः परन्तप। ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ। सर्वं कर्माखिलं पार्थ। ज्ञाने परिसमाप्यते। ज्ञाने परिसमाप्यते। श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन। तद्विद्धि प्रणिपातेन। परिप्रश्नेन सेवया। परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानम्। उपदेक्षन्ति ते ज्ञानम्। ज्ञानिनस्तत्त्वदर्शिनः। ज्ञानिनस्तत्त्वदर्शिनः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहम्। यज्ञात्वा न पुनर्मोहम्। एवं यास्यसि पाण्डव। एवं यास्यसि पाण्डव। येन भूतान्यशेषेण। येन भूतान्यशेषेण। द्रक्ष्यस्यात्मन्यथो मयि। द्रक्ष्यस्यात्मन्यथो मयि। यज्ञात्वा न पुनर्मोहमेवं यास्यति पाण्डव। यज्ञात्वा न पुनर्मोहमेवं यास्यति पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। यज्ञात्वा न पुनर्मोहमेवं यास्यति पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। यज्ञात्वा न पुनर्मोहमेवं यास्यति पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। अपि चेदसि पापेभ्यः। अपि चेदसि पापेभ्यः। सर्वेभ्यः पापकृत्तमः। सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव। सर्वं ज्ञानप्लवेनैव। वृजिनं सन्तरिष्यसि। वृजिनं सन्तरिष्यसि। अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निः। यथैधांसि समिद्धोऽग्निः। भस्मसात् कुरुतेऽर्जुन। भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि। ज्ञानाग्निः सर्वकर्माणि। भस्मसात् कुरुते तथा। भस्मसात् कुरुते तथा। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशम्। न हि ज्ञानेन सदृशम्। पवित्रमिह विद्यते। पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः। तत्स्वयं योगसंसिद्धः। कालेनात्मनि विन्दति। कालेनात्मनि विन्दति। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानम्। श्रद्धावान् लभते ज्ञानम्। तत्परः संयतेन्द्रियः। तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम्। ज्ञानं लब्ध्वा परां शान्तिम्। अचिरेणाधिगच्छति। अचिरेणाधिगच्छति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। अज्ञश्चाश्रद्धधानश्च। अज्ञश्चाश्रद्धधानश्च। संशयात्मा विनश्यति। संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो। नायं लोकोऽस्ति न परो। न सुखं संशयात्मनः। न सुखं संशयात्मनः। अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति। अग्नश्चाश्रद्धधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। अग्नश्चाश्रद्धधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगसंन्यस्तकर्माणम्। योगसंन्यस्तकर्माणम्। ज्ञानसञ्छिन्नसंशयम्। ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि। आत्मवन्तं न कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम्। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्न। न संशयम्। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम्। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। तस्मादज्ञानसम्भूतम्। तस्मादज्ञानसम्भूतम्। हृत्स्थं ज्ञानासिनात्मनः। हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगम्। छित्त्वैनं संशयं योगम्। आतिष्ठोत्तिष्ठ भारत। आतिष्ठोत्तिष्ठ भारत। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगमातिष्ठोत्तिष्ठ भारत। छित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगमातिष्ठोत्तिष्ठ भारत। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगमातिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः। ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः।